देवराजसेव्यमानपावनामृपाकजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दपण्डितं दिगम्बरं काशिकापुरादिनाथकालभैरवं वचे भानुकोटिभास्वरं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनम् कालकालमम्बुजाक्षमाक्षशूलमक्षरं काशिकापुरादिनाथकालभैरवम्बजे शूलटङ्कपाशदण्डपाणिमानि श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियम् काशिकापुराधिनाथ कालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थिरं समस्तलोकविग्रहं विनिक्वनन्मनोज्ञहें किङ्गिनीरसत्कटिं काशिकापुराधिनाथ कालभैरवं भजे धर्मसेतुपालकं स्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विधुं स्वर्णवर्णकेशपाशोभिताङ्गनिर्मलं काशिका पुराधिनाथपालभैरवं भजे रत्नपादुकाप्रभा नित्यमद्वितीयमिष्टदैवतं निरञ्जनम् मृत्युदर्पनाशनं करालद्रंष्टभूषणं काशिकापुराधिना कालभैरवं वचे अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुद्रशासनम् अष्टसिद्धिदायकं कपालमालिकादरं काशिकापुराधिनाथकालभैरवं भजे भूतसन्ननायकं विशालकीर्तिदायकं काशीवासिलोकपुण्यपापशोधकं विधुं नीतिमार्गकोविदं पुरातनं जगत्पतिम् काशिकापुराधिनाथ कालभैरवं भजे कालभैरवाष्टकं पटन्ति ये मनोहरं ज्ञानमुक्तिसाधकं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोपकोपतापनाशनं ते प्रयान्ति कालभैरवां ते प्रयान्ति శ్రీనిమంకరాచార్య విరచితం కాళభైరవాష్పం సంపూర్ణం